श्रीमद् वाल्मीकि रामायणं सुंदरकांडं द्विपञ्चाशः सर्गः। हनुमतः परुषोक्तया क्रुद्धो रावणस्तद्वद् आज्ञायति दूतवदस्य शास्त्रनिषिद्धत्वं दर्शयन् विभीषणस्तं प्रतिषेधति। सतस्य वचनं श्रुत्वा वानरस्य महात्मनः आज्ञापयद्वदं तस्य रावण क्रोधमूर्छितः वधेतस्य समाज्ञप्ते रावणेन दुरात्मना निवेदितवतो दौत्यं नानुमेने विभीषणः। तं रक्षोधिपतिं क्रुद्धं तत्र कार्यमुपस्थितं विदित्वा चिन्तयामास कार्यं कार्यविदोस्थितः निश्चितार्थस्ततः साम्ना पूज्यं शत्रुजिदह्रजम् उवाच हितमर्थ्यर्थं वाक्यं वाक्यविशारदः। शमस्वरोषं त्यज राक्षसेन्द्र प्रसीद मे वाक्यमिदं शृणुष्व वदं न कुर्वन्ति परावरज्ञा दूतस्य संतो वसुधाधिपेन्द्राः राजन् धर्मविरुद्धं च लोकवृत्तेश गर्हितं तव चा सदृशं वीरकपेरस्य प्रमापनं धर्मज्ञश्च कृतज्ञश्च राजधर्मविशारदः। परावरज्ञो भूतानां त्वमेव परमार्थिवित् गृहन्ते यदि रोषेण तवादृशोऽपि विचक्षणाः ततशास्त्रविपश्चित्त्वं श्रमयेव हि केवलं तस्मात् प्रसीद शत्रुघ्न राक्षसेन्द्र दुरासद। युक्तायुक्तं विनिश्चित्य दूतदण्डो विधीयतां विभीषण वच श्रुत्वा रावणो राक्षसेश्वरः कोपेन महता विष्टो वाक्यमुत्तरमब्रवीत् न पापानं वदे प्रापं विद्यते शत्रुसूदनं तस्मादिमं वदिष्यामि वानरं पापकारिणम्। अधर्ममूलं सह दोषयुक्तम् अनार्यजुष्टं वचनं निशम्य उवाच वाक्यं परमार्थतत्त्वं विभीषणो बुद्धिमतां वरिष्ठः। प्रसीद लङ्केश्वर राक्षसेन्द्र धर्मार्थतत्त्वं वचनं शृणुष्व दूतानवद्या समयेषु राजन् सर्वेषु सर्वत्र वदन्ति सन्तः। असंशयं शत्रुरयं प्रवृद्ध कृतं ह्यनेनापि प्रिय ह्यनेनापि प्रियमप्रिय प्रमेयं न दूतवद्यां प्रवदन्ति सन्तो दूतस्य दृष्टा बहवो हि दण्डाः। वैरूप्यमङ्गेषु कशाभिघातो मौण्ड्यं तथा लक्षणसन्निपातः। एतानि दूते प्रवदन्ति दण्डान् वदस्तु दूतस्य ननः श्रुतोऽस्ति। कथं न धर्मार्थविनीतबुद्धिः परावरप्रत्ययनिश्चितार्थः। भवद्वितः कोपवशे हि तिष्ठेत् कोपं न गच्छन्ति हि सत्त्ववन्तः। न धर्मवादी न च लोकवृत्ते न शास्त्रबुद्धि ग्रहणेषु वापि विद्येत कश्चित् तव वीर तुल्यस्त्वं ह्युत्तमः सर्वसुरासुराणाम्। पराक्रमोत्यसाहमनस्विनां च सुरासुराणामपि दुर्जयेन त्वया प्रमेयेण सुरेन्द्रसङ्घा जिताश्च युद्धेष्वसकृन्नरेन्द्राः। इत्थं विदस्यामर दैत्यशक्ति शत्रो शूरस्य वीरस्य तवाजितस्य कुर्वन्ति वीरा मनसाप्यलीकं प्राणैर्विमुक्ता न तु भोः पुरा ते न चाप्यस्य कप्पे गाते कञ्चित् पश्याम्यहं गुणं
चाप्यस्य कपेर्गाते कञ्चित् पश्याम्यहं गुणम् ते स्वयं पात्यतां दण्डो यैरयं प्रेषितः कपिः साधुर्वा यदि वा साधुः परैरेष समर्पितः ब्रुवन् परार्थं परवान् दूतो वदमर्हति अपि चास्मिन् हते नान्यं राजन् पश्यामि केचरम् इहयः परगा पुनरागच्छेत् परं पारं महोददेः तस्मान्नास्यवदेव यत्नः कार्य परपुरञ्जय भवान् सेन्द्रेषु वेदेषु यत्नमास्थातुमर्हति अस्मिन् विनष्टे न हि भूतमन्यं पश्यामि यस्तौ नरराजपुत्रौ युद्धाय युद्धप्रियदुर्विनीता बुधो जये यद्वै भवता विरुद्धौ पराक्रमोत्साहमनस्विनां च सुरासुराणामपि दुर्जयेन त्वया मनोनन्दन नैरुतानां युद्धाय निर्नाशयितुं न युक्तम् हिताश्च शूराश्च समाहिताश्च कुलेषु जाताश्च महागुणेषु मनस्विनः शत्रुभृतां वरिष्ठा कोपप्रशस्ता सुभृताश्च योगाः योधाः न देशेन बलस्य तावत् केचित्तवादेश कृतोद्य यान्तु तौ राजपुत्रा उपगृह्य मूढौ परेषु ते भावयितुं प्रभावं निशाचराणामदिदो अधिपोऽनुजस्य विभीषणस्योत्तमवाक्यनिष्ठम् जग्राह बुद्ध्या सुरलोकशत्रु महाबलो राक्षसराजमुख्यः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे द्विपञ्चाशः सर्गः।